लक्ष्मीवज्रञ्जात भानवे भानुतेजसे प्रह्लादपोषकायास्तु लक्ष्मीन्द्रहरये नमः सप्त स्वर्णसवर्णघुर्नदतिरुक्षाक्षं सटाके सरप्रोक्तं जीयात्तवेदं वपुः व्यात्तव्यात्त व्यात्त महादरे सखमुखम् खड्गाग्रवल्गन् महाजिह्वा निर्गम दृश्यमान सुमहादंष्ट्रायुवोड्डामरम् उत्सर्पद्वलिभङ्गभीषण हनुः ह्रस्वस्थवीयस्तरग्रीवम् नख क्रूरंशु दूरोल्बणम् व्योमोल्लङ्घ्य घनाघनोपमघन प्रध्वान निर्धावितस्पर्धालुप्रकरम् नमामि भवतस्तन्नारसिंहम् वपुः प्रह्लादह्लादनानि प्रणतसुरगणप्राणनप्रीणनानि प्रत्यूढस्थेम भीम प्रलयघनघटाघोषणारम्भणानि शुभ्यत्सप्ताम्बुधीनि क्षुरपरुष परुषन न क्षुण्ण शत्रोः अस्मद्भीतिव्यपोऽहम् विधततु नृहरे रक्तः साद्भुतानि कल्पान्तो जृम्भमाण प्रमथ परिवृढप्रौढलालाटवह्नि ज्वाला धिक्कार धुर्यः मध्ये ब्रह्माण्डभाण्डोदरकुहरमनेकान्त्यवस्थामवस्थाम् स्त्यानस्त्यानो ममायम् दलयतु गुरितम् श्रीन्द्रसिंहाट्टहासः मध्ये व्यानद्धवादन्धय गुणवलयाधानमन्था न भो भृन्मन्थेन कल्पन्त्वन्निद्ररुद्रोच्चतरणमरुकध्वानबद्ध्वाभ्यसूयः घोषोऽयम् कर्णघोरः क्षपयतु रहरेरोंहसाम् संहतिन्नः क्षुन्दा नो कल्पावधि समय समुजृम्भ दम्भोद कुम्भ स्फूर्ज दम्भोलि सङ्घस्फुर खर्व गर्व प्ररोहान् क्रीडा क्रोडेन्द्र घोणा सरभस विसरद् घोर घूर्घोरव श्रीः गम्भीरस्तेट्टहासो हर हर नृहरे रोहसा अम्हांसि हन्यात्